ॐ श्रीकृष्णाय परमात्मने नमः। ॐ श्रीकृष्णाय नमः। ॐ कमलानाथाय नमः। ॐ वासुदेवाय नमः। ॐ वासुदेवात्मजाय नमः। ॐ सनातनाय नमः। ॐ पुण्याय नमः। ॐ लीलामानुषविग्रहाय नमः। ॐ श्रीवत्सकौस्तुभधराय नमः। ॐ यशोदावत्सलाय नमः। ॐ हरये नमः। ॐ चतुर्भुजात्तचक्रास्य गदाशङ्खाद्युदायुधाय नमः। ॐ देवकीनन्दनाय नमः। ॐ श्रीशाय नमः। ॐ नन्दगोपप्रियात्मजाय नमः। ॐ यमुनावेगसंहारिणे नमः। ॐ बलभद्रप्रियानुजाय नमः। ॐ पूतनाजीवितहराय नमः। ॐ शकटासुरभञ्जनाय नमः। ॐ नन्दव्रजजनानन्दिने नमः। ॐ सच्चिदानन्दविग्रहाय नमः। ॐ नवनीतविलिप्ताङ्गाय नमः। ॐ नवनीतनटाय नमः। ॐ अनघाय नमः। ॐ नवनीतनवाहाराय नमः। ॐ मुचुकुन्दप्रसादकाय नमः। ॐ षोडशस्त्रीसहस्रेशाय नमः। ॐ त्रिभङ्गिने नमः। ॐ मधुराकृतये नमः। ॐ शुकवागमृताभिन्दवे नमः। ॐ गोविन्दाय नमः। ॐ योगिनां पतये नमः। ॐ वत्सवाटचराय नमः। ॐ अनन्ताय नमः। ॐ धेनुकासुरभञ्जनाय नमः। ॐ तृणीकृततृणावर्ताय नमः। ॐ यमलार्जुनभञ्जनाय नमः। ॐ उत्तालतालभेत्रे नमः। ॐ तमालश्यामलाकृतये नमः। ॐ गोपगोपीश्वराय नमः। ॐ योगिने नमः। ॐ कोटिसूर्यसमप्रभाय नमः। ॐ इलापतये नमः। ॐ परञ्ज्योतिषे नमः। ॐ यादवेन्द्राय नमः। ॐ यदूद्वहाय नमः। ॐ वनमालिने नमः। ॐ पीतवाससे नमः। ॐ पारिजातापहारकाय नमः। ॐ गोवर्धनाचलोद्धर्त्रे नमः। ॐ गोपालाय नमः। ॐ सर्वपालकाय नमः। ॐ अजाय नमः। ॐ निरञ्जनाय नमः। ॐ कामजनकाय नमः। ॐ कञ्जलोचनाय नमः। ॐ मधुघ्ने नमः। ॐ मधुरानाथाय नमः। ॐ द्वारिकानायकाय नमः। ॐ बलिने नमः। ॐ वृन्दावनान्तसञ्चारिणे नमः। ॐ तुलसीदामभूषणाय नमः। ॐ श्यमन्तकमणेर्हर्त्रे नमः। ॐ नरनारायणात्मकाय नमः। ॐ कुब्जाकृष्टाम्बरधराय नमः। ॐ मायिने नमः। ॐ परमपुरुषाय नमः। ॐ मुष्टिकासुरचाणूरमल्लयुद्धविशारदाय नमः। ॐ संसारवैरिणे नमः। ॐ कंसारये नमः। ॐ मुरारये नमः। ॐ नरकान्तकाय नमः। ॐ अनादिब्रह्मचारिणे नमः। ॐ कृष्णाव्यसनकर्षकाय नमः। ॐ शिशुपालशिरच्छेत्रे नमः। ॐ दुर्योधनकुलान्तकाय नमः। ॐ विदुराक्रूरवरदाय नमः। ॐ विश्वरूपप्रदर्शकाय नमः। ॐ सत्यवाचे नमः। ॐ सत्यसङ्कल्पाय नमः। ॐ सत्यभामारताय नमः। ॐ जयिने नमः। ॐ सुभद्रापूर्वजाय नमः। ॐ विष्णवे नमः। ॐ भीष्ममुक्तिप्रदायकाय नमः। ॐ जगद्गुरवे नमः। ॐ जगन्नाथाय नमः। ॐ वेणुनादविशारदाय नमः। ॐ वृषभासुरविध्वंसिने नमः। ॐ बाणासुरबलान्तकाय नमः। ॐ युधिष्ठिरप्रतिष्ठात्रे नमः। ॐ बर्हिबर्हावतंसकाय नमः। ॐ पार्थसारथये नमः। ॐ अव्यक्ताय नमः। ॐ गीतामृतमहोदधये नमः। ॐ काळीयफणिमाणिक्यरञ्जितश्रीपदाम्बुजाय नमः। ॐ दामोदराय नमः। ॐ यज्ञभोक्त्रे नमः। ॐ दानवेन्द्रविनाशकाय नमः। ॐ नारायणपरब्रह्मणे नमः। ॐ जलक्रीडासमासक्तगोपीवस्त्रापहारकाय नमः। ॐ पन्नगाशनवाहनाय नमः। ॐ पुण्यश्लोकाय नमः। ॐ तीर्थकराय नमः। ॐ वेदवेद्याय नमः। ॐ दयानिधये नमः। ॐ सर्वतीर्थात्मकाय नमः। ॐ सर्वग्रहरूपिणे नमः। ॐ परात्पराय नमः। ॐ श्रीकृष्णपरब्रह्मणे नमः। ॐ श्रीकृष्णपरमात्मने नमः। अष्टोत्तरशतनामावलिं समर्पयामि।